अथ श्री मातंगी कवचम्। श्रीदेव्युवाच साधु साधु महादेव कथयस्व सुरेश्वर मातंगी कवचम् दिव्यम् सर्वसिद्धिकरम् नृणाम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि मातंगी कवचम् शुभम् गोपनीयम् महादेवी मौनी जापं समाचरेत् विनियोगः। ओम अस्य श्री मातंगी कवचस्य श्री दक्षिणामूर्तिः ऋषिः विराट छन्दः श्री मातंगी देवता चतुर्वर्ग सिद्धये पाठे विनियोगः। ओम शिरो मातंगिनी पातो भुवनेषु चक्षुषी तोडला कर्णयुगलं त्रिपुरा वदनं मम पातु कंठे महामाया हृदि माहेश्वरी तथा त्रिपुष्पा पार्श्वयोः पातु गुदे कामेश्वरी मम ऊर्ध्वे तथा चण्डी जङ्घयोश्च हरप्रिया महामाया मादयुग्मे सर्वाङ्गेषु कुलेश्वरी अङ्गप्रत्यङ्गकं चैव सदा रक्षतु वैष्णवी ब्रह्मरन्ध्रे सदा रक्षेन् मातंगी नाम संस्थिता रक्षे नित्यं ललाटे सा महापिशाचिनीति च नेत्रयोः सुमुखी रक्षेत् देवी रक्षतु नासिकां महापिशाचिनी पायान् मुखे रक्षतु सर्वदा लज्जा रक्षतु मां दन्तान् चोष्ठौ सम्मार्जनीकरा चिबुके कण्ठदेशे च ठकार तृतीयं पुनः सविसर्ग महादेवी हृदयं पातु सर्वदा नाभिरक्षतु मां लोला कालिकावत्तलोचने उदरे पातु चामुण्डा लिङ्गे कात्यायनी तथा उग्रतारा गुदे पातु पादौ रक्षतु चाम्बिका भुजौ रक्षतु शर्वाणि हृदयं चण्डभूषणा जिह्वायां मातृका रक्षेत् पूर्वे रक्षतु पुष्टिका विजया दक्षिणे पातु मेधा रक्षतु वारुणे नैऋत्यां सुदया रक्षेत् वायव्यां पातु लक्ष्मणा ऐशान्यां रक्षेन् मां देवीं मातंगी शुभकारिणी रक्षेत् सुरेशी चाग्नेये बगला पातु चोत्तरे ऊर्ध्वं पातु महादेवी देवानां हितकारिणी पाताले पातु मां नित्यं वशिनी विश्वरूपिणी प्रणवं च ततो माया कामबीजं च कूर्चकम् मातंगिनी टेयुतास्त्रं वह्निजायावधिर्पुनः सार्धेकादश वर्णा सा सर्वत्र पातु मां सदा फलश्रुतिः इति ते कथितं देवी गुह्यात् गुह्यतरं परम् त्रैलोक्यमङ्गलं नाम कवचं देवदुर्लभम् यः इदं प्रपठे नित्यं जायते सम्प्रदालयम् परमैश्वर्यमतुलं प्राप्नुयान्नात्र संशयः गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेत् यदि ऐश्वर्यं सुखवित्वं च वाक्सिद्धिं लभते ध्रुवम् नित्यं तस्य तु मातंगी महिला मङ्गलं चरेत् ब्रह्मा विष्णुश्च रुद्रश्च ये देवासुरसत्तमाः ब्रह्म राक्षस वेतालाः ग्रहाद्याः भूतजातयः तं दृष्ट्वा साधकं देवी लज्जायुक्ता भवन्ति ते कवचं धारयेद्यस्तु सर्वा सिद्धि लभेत् ध्रुवम् राजानोऽपि च दासत्वं षट्कर्माणि च साधयेत् सिद्धो भवति सर्वत्र किमन्यैर्बहुभाषितैः इदं कवचमज्ञात्वा मातंगीं यो भजेन्नरः अल्पायुर्निधनो मूर्खो भवत्येव न संशयः गुरौ भक्तिः सदा कार्या कवचे च दृढा मतिः।